ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। तत्र प्रकरणस्यास्य अस्माकं क्रमे 39 पाठः गतपाठः प्रवृत्तः। अस्मिन् 39 पाठे तत्र भस्यटेर्लोपः इति सूत्रव्याख्यायां शब्देन्दुशेखरस्य कश्चन विचारः विहितः, सः अस्माभिः श्रुतः। नाम तत्र पन्थानम् आत्मनः इच्छति इति पथीयति इत्यादयः प्रयोगाः भाष्यविरोधात् उपेक्ष्याः। एतेषां प्रयोगाणाम् अथवा अस्य प्रयोगस्य तत्र समर्थनं प्रतिपादनं वा प्रौढमनोरमायां तत्त्वबोधिन्यां च यत् कृतं तद् शब्देन्दुशेखरकारेण अर्थात् श्रीमता भट्टोजी नागेशभट्टेन तत् खण्डितं वर्तते। तदनन्तरं तत्र नाम मन्थाः मथिन् शब्दस्य मन्थः मन्थानो मन्थान इत्यादीनि रूपाणि साधितानि। ऋभुक्षिन् इत्यस्य शब्दस्य ऋभुक्षाः ऋभुक्षाणो ऋभुक्षाणः इत्यादीनि च रूपाणि साधितानि। स्त्रीलिङ्गे तु तत्र उक्तं नान्तलक्षणे ङीपि अर्थात् ऋन्नेभ्यो ङीपि यत् पूर्वं पठितं तस्मिन् ङीपि सति भत्वाट्टिलोपः, ङीपि परतः भत्वाट्टिलोपः भवति इन् इत्यस्य। अतः सुपथी सुमथी नगरी इत्येवं रीत्या रूपाणि स्त्रीलिङ्गे भवन्ति इति। अनृभुक्षीसेना इत्यपि तत्र स्त्रीलिङ्गे रूपं दृष्टम्, अनृभुक्षी इति ङीबन्तम्। ततः आत्वं नपुंसकलिङ्गे न भवति इत्युक्तं। कुतः? नलुमताङ्गस्येति प्रत्ययलक्षणनिषेधात्। अतः सुपथि वनम् इत्येव भवति इति तत्र नपुंसकलिङ्गे रूपं पठितं। तत्र सुपथि सुपथी सुपन्थानि इत्यादीनि रूपाणि अस्माभिः साधनीयानि वर्तन्ते। सद्यः तत्र सुपथि इति एकमेव रूपं साधितं। प्रसङ्गवशात् तत्र नपुंसकलिङ्गचर्चा क्रियमाणा वर्तते, यतोहि स्त्रीलिङ्गस्यापि रूपाणि अत्र उक्तानि। नपुंसकलिङ्गे कथम् एतेषां सुपथिन् इत्यादीनां रूपाणि स्युः इति चर्चा अत्र आरब्धा वर्तते। तस्मिन्नेव क्रमे वयं सम्बुद्धौ नपुंसकानां न लोपो वा वाच्यः इति वार्तिकं पठितवन्तः। नाम नपुंसकलिङ्गे विद्यमानानां सम्बुद्धौ परतः तत्र विकल्पेन लोपः वक्तव्यः। हे सुपथिन् हे सुपथि इति सम्बुद्धौ उदाहरणद्वयं भवति इति अस्माभिः तत्र पठितम्। अस्मिन् एव क्रमे वयम् अग्रे पठन्तः स्मः। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। यद्यपि भाष्ये नपुंसकानाम् इत्येव पठितं, तथापि हे चर्म इति भाष्ये सम्बुद्धावेव उदाहृतत्वात् तन्मात्रविषयत्वम् अस्य इति भावः।
सम्बुद्धेर्लुकालुप्तत्वात् सम्बुद्धिपरत्वाभावात् नङि सम्बुद्ध्योः इति निषेधः प्रवृत्तेः नित्यं न लोपप्राप्तौ विकल्पार्थोऽयम् आरम्भः। एवं खलु। नङि सम्बुद्ध्यो इत्यस्य निषेधस्य प्रवृत्तिर्न भवति स्म। कुतः? लुकालुप्तत्वात्। प्रत्ययलक्षणत्वेन परतः प्रत्ययः न लभ्यते स्म इति। अतः विकल्पनिमित्तकः अयम् आरम्भः। सम्यक्। ततः तत्र कश्चन पक्षः आरब्धः आसीत्। ननु नलोपपक्षे ह्रस्वस्य गुणः इति सम्बुद्धौ परतः गुणे कर्तव्ये नलोताङ्गस्य इति निषेधस्य अनित्यत्वात् हेवारे इतिवत् गुणविकल्पः स्यात् इत्यत आह। पूर्वमपि नपुंसकलिङ्गेषु रूपद्वयं सर्वत्र साधितं खलु। हेवारी तद्वत् प्रकृते अपि गुणः स्यात् न लोपः यस्मिन् पक्षे भवति तस्मिन् पक्षे। वानवः। तथा चेत् तर्हि तत्र हेवारे इत्यपि रूपं स्यात्, परन्तु तथा रूपं नेष्टम् इति कृत्वा अग्रे तस्य समाधानं वक्ष्यते। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं 29 पाठः अथवा नवविंशः पाठः अथवा 29 पाठः गतपाठः अस्माकं क्रमे तत्र सम्पन्नः। अधुना तावत् 30तमः पाठः अथवा 30 पाठः हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र भवति आरब्धः। तत्र उच्यते नलोपस्सुविति द्विवचन इति मूले पश्यन्तु। नलोपस्सुपस्वरसंज्ञातुकविधिषु इति नलोपस्य असिद्धत्वात् ह्रस्वस्य गुणो न इति। नलोपः सुपस्वरसंज्ञातुकविधिषु एवं किल। ह्रस्वस्य गुणः सम्बुद्धौ परतः ह्रस्वस्य गुणः भवतु एवं खलु। अतः सुपं निमित्तीकृत्य अयं विधिः जायमानः वर्तते। अतः सुपविधिः अत्र वर्तते। लोपः सुपस्वरसंज्ञातुग्विधिषु प्रति। तर्हि प्रकृते सुविधिः अस्ति यदि तर्हि अस्मिन् सुविधौ नलोपः असिद्धः स्यात्। तदेव व्याख्याता कथयति। न व्याख्यात्रा तु इङ्गितमेव अत्र कृतं। तर्हि नलोपः सुविधि नाम तदेव नाम नलोपः असिद्धः यदि वर्तते तर्हि राजभ्याम् इत्यादौ यथा नकारव्यवधानं लभ्यते तद्वत् प्रकृतेपि नकारव्यवधानं लभ्यते। नकारव्यवधानात् प्रकृते सुप्रत्यये परतः ह्रस्वस्य गुणः इत्यनेन ह्रस्वस्य गुणः न भवति। यतोहि ह्रस्वान्तः अधुना अयं शब्दः नास्ति, अयं तु नकारान्तः वर्तते। वानवः नकारान्तः चेत् कथं वा गुणः सम्भवति? न खलु सम्भवति। अतः रूपद्वयमेव अत्र। हे सुपथिन्, हे सुपथि इति भावः। अग्रे इङ्गितं करोति। द्विवचन इति मूले पश्यन्तु। द्विवचने भत्वा टिलोपः कथयति। सुपथिन् शब्दात् औङः शी भावे। द्विवचने औ इत्यस्य स्थाने शी इति क्रियते खलु। तस्य स्थाने शी भवति। नपुंसकाच्च इति पठितं पूर्वम्।
कथे शीभावे सति असर्वनामस्थानत्वेन भत्वात् एवं खलु। भस्यटेर्लोपः इति इनः लोपे सुपथी इति रूपम् इत्यर्थः। एवं खलु। सुपथिन् शब्दात् औङः शीभावे, औङ इत्यस्य स्थाने शीभावे सति इति खलु उच्यते। आम्, असर्वनामस्थानत्वात् सर्वनामस्थानत्वम् अस्य नास्ति। कुतः? सुडनपुंसकस्य, अतः भत्वं लभ्यते। भत्वं लभ्यते चेत् भसिटेर्लोपः इति इनः लोपः भवति। सुपथी इति रूपम् इत्यर्थः। तर्हि सुपथि इति एकवचने क्षन्तव्यः, सत्यं पूर्वमुक्तं खलु। सुपथिवनं, सुपथि इति एकवचने, सुपथी इति द्विवचने, नाम सुपथी वने, सुपथी द्वे वने। बहुवचने तु सुपन्थानि इति रूपं। तदेव कथयति। शाविति मूले उक्तं खलु। शौ अर्थात् बहुवचनस्य विषयः भवति। शि इति आदेशः झषसोः भवति खलु। अतः कथयति शौ सर्वनामस्थानत्वात् सुपन्थानि। कथयति सुपथिन् शब्दात् झषसोः शीभावे सति तस्य सर्वनामस्थानत्वात् शी सर्वनामस्थानम् इत्युक्तमस्ति खलु। सुपथिन् शी, सुपथिन् इ, इतोति इत्यत्वेन इकारस्य स्थाने अकारः। सुपथन् इ, थोन्तः इति तस्य तन्धादेशः। सुपन्थन् इ, नान्तत्वात् दीर्घे, सर्वनामस्थाने च असमुक्तौ। सुपन्थान् इ, दीर्घे कृते सुपन्थानि इति रूपम् इत्यर्थः। तर्हि सुपथि, सुपथी, सुपन्थानि। हे सुपथिन्, हे सुपथि, हे सुपथी, हे सुपन्थानि इति सम्बोधनम्। द्वितीया विभक्तेः एकवचने तदेव तद् कथयन् अस्ति मूले, पश्यन्तु। पुनरपि सुपथि, सुपथी, सुपन्थानि, अर्थात् द्वितीया विभक्तेः एकवचने अपि तान्येव रूपाणि यानि अस्माभिः प्रथमाविभक्तेः एकवचने साधितानि। सुपथि, सुपथी, सुपन्थानि इत्येव, इति इमान्येव। समीचीनम्। ततः मूले तृतीया विभक्तेः एकवचनस्य रूपं दत्तं। सुपथः, सुपथा, सुपथिभ्यां, सुपथिभिः, एवं किल। चतुर्थी विभक्तेः एकवचनस्यापि रूपं मूले दत्तं। सुपथे, एवं खलु। भस्यटेर्लोपः भविष्यति यदि भत्वम् अस्ति। द्विवचने बहुवचने तु भत्वाय अवसरः नास्ति, अतः तत्र न लोपः एव भविष्यति। अतः सुपथिभ्यां, सुपथिभ्यः, मूले उक्तं सुपथिभ्याम् इत्यादि, इत्यादिना अन्यानि अपि रूपाणि अत्र अवगन्तव्यानि। पञ्चमी विभक्तेः एकवचने तदेव सुपथः, सुपथिभ्यां, सुपथिभ्यः। षष्ठ्यां सुपथः, द्विवचने सुपथोः। सर्वत्र भत्वं वर्तते अजादिविभक्तौ परतः, अतः टेर्लोपः, भस्यटेर्लोपः इत्यनेन कुर्वद्भिः भाव्यम्। बहुवचने सुपथां, सप्तमी विभक्तेः एकवचने सुपथि, सुपथोः, सुपथिषु इत्यादीनि रूपाणि अत्र साधनीयानि। एवमेव मथिन् शब्दस्यापि रूपाणि वक्तुं शक्यन्ते नपुंसकलिङ्गे।
सुमति सुमथी सुमंथानि। हे सुमथि हे सुमथिन्, हे सुमथि हे सुमंथानि। हे तदनन्तरं द्वितीया एवमेव सुमति सुमथि सुमंथानि। सुमथा सुमथिभ्यां सुमथिभिः, सुमथे सुमथिभ्यां सुमथिभ्यः, सुमथः सुमथिभ्यां सुमथिभ्यः, सुमथोः सुमथः सुमथोः सुमथां, सुमथि सुमथोः सुमथिषु। एवं खलु इति अत्र भवति रूपम्। एवमेव ऋभुक्षन् इत्यत्रापि कल्पयितुं शक्यते वा नपुंसकलिङ्गे। शोभनः ऋभुक्षः, ऋभुक्षाः अर्थात् राजा यस्य वनस्य तद्वनं ऋभुक्षिन् यण भविष्यति खलु। उकारस्य वकारः भविष्यति। स्वभुक्षिन् स्वभुक्षी यणः परं वकारस्य वकारे ऋवर्णः लब्धः स्यात्। स्वभुक्षिवनं यद्यपि तथा अभिधानं न स्यात्। एवं खलु। सुमथि इत्यत्रापि सुशोभनं मन्थाः यस्मिन् गृहे तद् इदं गृहं सुमथिगृहम् इति बहुव्रीहिण तत्रापि निर्वाहः कर्तुं शक्यते। सङ्गत्यर्थम् अथवा तादृशः प्रसङ्गः कल्पयितुं शक्यते इति भावः। एवं किल। ततश्च पथिन् इत्यादयः ये शब्दाः तेषां शब्दानां विशेषः अत्र सम्पन्नो भवति। समीचीनम्। आम्, अधुना अग्रे अग्रिमशब्दस्य विमर्शे प्रविशामः। यद्यपि अग्रे सूत्रम् अस्ति मूले साक्षात्, तथापि वयं व्याख्याता अग्रे किं पठनीयमस्ति इति यत् सूचयन् अस्ति तत् विषये पश्यामः। पञ्चन् शब्दः नित्यबहुवचनान्तः। नकारान्तान् खलु वयं पठन्तः स्मः। अतः नकारान्तेषु तत्र पुल्लिङ्गे यावन्तः विचाराः भवितुमर्हन्ति तावतः सर्वानपि यत्र आनीय उपस्थापितवान् अस्ति ग्रन्थकारः। सम्यक्। अतः संख्याशब्देषु अपि नान्ताः शब्दाः बहवः सन्ति। पञ्चनित्यतः आरभ्य दशान्ताः याः संख्याः वर्तन्ते ताः सर्वाः अपि नान्ताः एव। मध्ये एका संख्या नान्ता नास्ति, षष्ठी संख्या या भवति अर्थात् षट्, सा शान्ता वर्तते। तद्विषये अपि पठिष्यते। सद्यः नान्तानां विषये उच्यमानं वर्तते। कथयति पञ्चन् शब्दः नित्यबहुवचनान्तः। एकवचनं नास्ति, द्विवचनं नास्ति, बहुवचनम् एव वर्तते। अग्रे उक्तं तस्य षट्संज्ञाकार्यं लुकं विधास्यन् षट्संज्ञामाह। तत्र षट्संज्ञाकार्यं विधेयं। षट्संज्ञाकार्यं किं? लुक्। षड्भ्यो लुक् नाम जषसोः लुक् भविष्यति। तर्हि षड्भ्यो लुक् इत्यनेन षड्संज्ञकेभ्यः विहितयोः जषसोः लुक् भवति इति उच्यते। परन्तु षड्संज्ञकाः के इति खलु ज्ञातव्यं। केषां षट्संज्ञा भवति इति किल ज्ञातव्यम्। अतः तदर्थं तत्र
सूत्रं पठ्यते। ष्णान्ता षट् इति सूत्रे द्वे पदे स्तः। ष्णान्ता इति प्रथमान्तं पदं भवति, प्रथमविभक्तेः एकवचनान्तं भवति। षट् इति अपि प्रथमान्तं भवति। व्याख्याता षणान्ता इत्यस्य पदस्य विग्रहं प्रदर्शयति, पश्यन्तु। षच नश्च ष्णौ, एवं खलु इतरेतरयोगद्वन्द्वः भवति। कथयति ष्टुत्वेन णः, नाम षच नश्च इति यदा सन्धिकार्यं नाम संहिता यदा अत्र जाता समासकारणात्, तदा स्तोः ष्टुना ष्टुः इति विधानेन नकारः यः वर्तते तस्य नकारस्य णत्वं भवति, एवं खलु। अतः ष्णौ इति श्रूयते। कथयति ष्णौ अन्तौ यस्याः सा ष्णान्ता, बहुव्रीहि समासो भवति। आहत्य इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिः भवति, नाम एषः तादृशः बहुव्रीहिः वर्तते यस्य गर्भे इतरेतरयोगद्वन्द्वसमासः भवति इति। एवं किल। ततः अग्रे कथयति बहुगणवतुरतिसङ्ख्या इत्यतः सङ्ख्या इत्यनुवर्तते। वयं पश्यन्तः स्मः प्रथमाध्यायस्य प्रथमपादस्य तत्र 24तमम् एव इदं तत्र सूत्रं भवति। कथयति तच्च पूर्वसूत्रे बहुगणवतुरति परमपि शब्दाधिकारात् इह पंच षड् इत्यादि प्रसंग प्रसिद्ध संख्याबोधक शब्द परम आश्रीयते। बहुगणवतुरतिषु षणान्तत्व असंभवात्। सरलार्थमादौ पंक्तेः वदामि। गतसूत्रात् संख्या इत्यनुवर्तते। गतसूत्रं किं? बहुगणवतुरतिसंख्या। तर्हि अत्र सूत्रार्थः कः फलितः भवति? नाम षकारान्ता नकारान्ता च या काचित् संख्या वर्तते सा संख्या षट्संज्ञा भवति। तस्य संख्यावाचकस्य शब्दस्य षट् इति नाम भवति। षट्संज्ञा इत्युच्यते। एषा संज्ञा वर्तते, न तु 1 2 3 4 5 6 इति षट् यदुच्यते तत् न। एषा संज्ञा वर्तते। तर्हि गतसूत्रात् संख्या इत्यनुवर्तते। संख्या तु षकारान्ता अथवा नकारान्ता एव न भवति खलु। गतसूत्रे बहु गण वतु डति बहुशब्दस्य संख्या संज्ञा भवति, एवं खलु। गण शब्दस्य संख्या संज्ञा भवति, वतु प्रत्ययान्तस्य संख्या संज्ञा भवति, डति प्रत्ययान्तस्यापि संख्या संज्ञा भवति। अस्माभिः पूर्वं सूत्रं पठितमस्ति इदम्, एवं किल। तर्हि प्रकृते नाम एतेषामपि षट्संज्ञा स्यात्, यतोहि संख्यानुवर्तते किल गतसूत्रात्। संख्या च षकारान्ता नकारान्ता एव न भवति। बहुगणादयः ये सन्ति तेषामपि संख्यासंज्ञा भवति। अतः तेषामपि षट्संज्ञा स्यात् बह्वादीनां पूर्वसूत्रे परिगणितानाम् इति तत्र उच्यते। भोः तथा न भवति। तेषामपि बह्वादीनामपि संख्यासंज्ञा अस्ति इति अङ्गीक्रियते, परन्तु
तेषां संख्यासंज्ञायां सत्यामपि तेषां षट्संज्ञा न भवति। कुतः? तेषां षणान्तत्वं नास्ति। बह्वादिषु ये तत्र चत्वारः परिगणिताः तेषां षकारान्तत्वं नास्ति, नकारान्तत्वं नास्ति। अतः अत्र षणान्ता इति ग्रहणसामर्थ्यात् या संख्या षकारान्ता या च संख्या नकारान्ता तस्याः एव षट् इति संज्ञा भवति, नान्यस्याः। एवं खलु? तदेव पुनः इदानीं भवन्तः व्याख्यातुः एतां पङ्क्तिं पठन्ति अवगमनं भवति। पश्यन्तु, तच्च पूर्वसूत्रे नाम संख्या इत्यनुवर्तते इत्युक्तं खलु। पूर्वसूत्रे बहुगणवतुडति परमपि शब्दाधिकारात् इह यद् अनुवर्तते, किम् अनुवर्तते? संख्या इत्यनुवर्तते इत्युक्तं खलु। पूर्वसूत्रे बहुगणवतुडति परमपि नाम बहुगणवतुडति इत्यादीनामपि संख्यासंज्ञा उक्ता वर्तते। कथयति? शब्दाधिकारात् इह नाम प्रकृते शब्दाधिकारवशात् प्रकृते पञ्चषड् इत्यादि प्रसिद्धसंख्याबोधकशब्दपरमाश्रीयते। नाम प्रकृते विशिष्टयोः शब्दयोः अधिकारः वर्तते। कुतः? षणान्ता इति पदनिवेशकारणात्। अतः षकारान्तः यः संख्याशब्दः अथवा यत् संख्याशब्दस्वरूपम् अथवा नकारान्तं यत् संख्याशब्दस्वरूपं तदेव अत्र स्वीक्रियते। कुतः? बहुगणवतुडतिषु षणान्तत्वा असम्भवात्। नाम तेषु तु षणान्तत्वमेव न लभ्यते भोः इति। एवं खलु इति तत्र उच्यते। एवं तर्हि स्पष्टं यत् या संख्या शान्ता वर्तते, षष् इति संख्या एव शान्ता भवति, नान्या। या च संख्या नान्ता वर्तते, पञ्चन् इति शब्दात् दशान्ताः, दशान्ताश्च संख्याः नवदशन् अथवा एकोनविंशन् नवदशन् एतावत् पर्यन्ताः भवन्ति। एवं खलु? आहत्य तत्र 14 संख्याः नान्ताः भवन्ति। तेषु एव एका शान्ता अपि पठिता भवति, षष् इति। अस्तु। आं तर्हि षट् संज्ञा केषां भवति इति अस्माभिः ज्ञातम्। अग्रे गच्छामः। तर्हि पञ्चन् शब्दः वर्तते, नित्यबहुवचनान्तः वर्तते। तस्मात् प्रथमाविभक्तेः बहुवचने एकवचनं द्विवचनं तु न भवत्येव। अतः प्रथमाविभक्तौ जस् प्रत्ययः भवति, द्वितीयायां विभक्तौ शस् प्रत्ययः भवति। सम्यक्। पञ्चनित्यस्य च षट् संज्ञा अस्ति इति अस्माभिः ज्ञातं वर्तते एव। अतः तत्र षट् संज्ञां निमित्तीकृत्य यत् कार्यं तत् कार्यम् इह अग्रे स्मार्यते। नाम तत् सूत्रं पूर्वमस्माभिः पठितं वर्तते। षड्भ्यो लुक् मूले पश्यन्तु। कति इति रूपसाधनवेलायां पूर्वम् इकारान्तनपुंसकलिङ्गप्रपञ्चे अथवा प्रसङ्गे इदम् अस्माभिः साधितमासीत्, भवन्तः स्मरेयुः। एवं किल? कथयति षड्भ्यो लुक् इति अग्रे कथयति। अनेन जश्शसोः लु इति शेषः इति। एवं खलु? तर्हि पञ्चन् पञ्चन् इति लभ्यते। न लोपः प्रातिपदिकान्तस्य इत्यनेन सूत्रेण नकारस्य लोपः भवति। पञ्च पञ्च इति उभयत्रापि लभ्यते। तदेव कथयति अग्रे। पञ्च पञ्च मूले रूपद्वयं दत्तं खलु। पञ्च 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 अर्थात् प्रथमं पञ्च इति रूपं प्रथमाविभक्त्यां
अत्यन्तम् अथवा प्रथमाविभक्तौ भवति, द्वितीयं पञ्चरूपं द्वितीयायां विभक्तौ भवति नित्यबहुवचनान्ततया। समीचीनं। कथयति जषसोः लुकि न लोपः इति भावः। नाम जषसोः षड्भ्यो लुक् इत्यनेन लुक् भवति, अतः न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्यापि लोपः भवति। पदत्वं तु अस्त्येव। तर्हि षड्भ्यो लुक् इत्यस्य प्रवृत्त्यर्थं प्रकृतिषणान्ता षट् इति षट्संज्ञा उक्ता इति भावः। सम्यक्। इदानीम् अग्रे प्रत्युदाहरणानि प्रस्तूयन्ते। दलप्रयोजनम् उच्यते। किं कथ्यते? संख्या किमिति मूल्योक्तं खलु। संख्या किं? विप्रुषः, पामानः। कथयति संख्याग्रहणानुवृत्ते किं फलम् इति प्रश्नः। भोः, संख्या ग्रहणं कुतः क्रियते? तस्य प्रयोजनं किम् इत्येतत् विप्रुषः पामानः इति उच्यते। अर्थात् विप्रुषः पामानः इत्यत्र क्रमशः षकारान्तं नकारान्तं च यत् प्रातिपदिकं भवति, तयोः अपि जषसोः परतः नकारस्य लोपः यथा न स्यात् तदर्थं प्रकृते संख्याग्रहणं क्रियते इति भावः। कथयति विप्रुष शब्दस्य पामन् शब्दस्य च षणान्तत्वे अपि। विप्रुषः इत्यत्र मूलशब्दः विप्रुष इति भवति, षकारान्तः। पामानः इत्यत्र पामन् इति शब्दः भवति, नकारान्तः। कथयति षणान्तत्वेपि संख्यावाचकत्वाभावेन, नाम संख्यावाचकौ एतौ शब्दौ न स्तः। षट्संज्ञा विरहात्, अतः षट्संज्ञा न भवति, षट्संज्ञायाः विरहः भवति, नाम षट्संज्ञायाः अभावो भवति। ततः परस्य जसो न लुक् इति भावः। नाम ततः परतः विद्यमानः यः जस् तस्य लुक् न भवति इति भावः। एवं खलु। अतः जसि सति विप्रुषः इत्येव तत्र रूपं भवति। एवं किल। एवञ्च तत्र जसि सति पामन् शब्दस्य पामानः इति च भवति। तत्र उपधः दीर्घः भवति, पामानः इति भवति। समीचीनम्। अन्यानि तु रूपाणि एतेषां षकारान्तपुल्लिङ्गनिरूपणवेलायाम् अथवा न तदेव। पामानः इत्यत्र तु राजन् राजानः इति यथा तद्वत्। षकारान्तम् अग्रे कदाचित् चर्च्येत, तदा द्रक्ष्यामः। अन्यथा बहुवचने विप्रुषः इति रूपं तु अस्माकं स्पष्टमेव, नाम प्रत्युदाहरणत्वेन प्रकृते। इदानीं विशिष्टः कश्चन विचारः अग्रे अत्र क्रियमाणः वर्तते। तत्र तं विचारं भवन्तः, यः विचारः अधुना उपस्थाप्यमानः वर्तते, पूर्वं सम्यक्तया श्रुतवन्तः सन्ति, अवगतवन्तः अपि स्युः इति अहम् अनुमिनोमि। कुतः चेत् तत्र सन्निपातलक्षणो विधिर्निमित्तं तद्विघातस्य इति परिभाषापठनवेलायां तत्र अजन्ताधिकारे एषा परिभाषा अस्माभिः पठिता आसीत्, भवन्तः स्मरेयुः। तत्र अस्याः परिभाषायाः पठनवेलायाम् अस्याः परिभाषायाः किम् उदाहरणं सम्भवति इति मया उक्तम् आसीत्। तत्र उदाहरणत्वेन शतानि सहस्राणि इत्यादीनि रूपाणि भवतां पुरतः मया स्थापितानि आसन्। यतोहि परिभाषायाः प्रयोजनं किं, केषु उदाहरणेषु एषा परिभाषा कार्यं करोति इति यदि आदौ स्पष्टं स्यात्, तर्हि तत्र रामाय इत्यादिषु परिभाषायाः अप्रवृत्तिः अपि
अस्माकं स्फुटा स्यात् इति कृत्वा तत्र अयं विषयः भवतां पुरतः अस्माभिः उक्तः आसीत्। सः विषयः ध्यानेन श्रुतश्चेत् अत्र अग्रे विषयस्य अवगमने कालः अपेक्षितः इति नास्ति, तथापि वयं व्याख्यायां प्रतिपङ्क्ति आदाय अग्रे गच्छामः। अत्र कश्चन पूर्वपक्षः। ननु शतशब्दात्, पूर्वपक्षो वा अवतरणिका वा कथयति, ननु शतशब्दात् जश्चसोः शिभावे जस् अपि च शस् इत्यनयोः स्थाने शिभावः अर्थात् शि इति आदेशः क्रियते नपुंसकलिङ्गे। कथयति, नपुंसकस्य झलजः इति नुमि का स्थितिः जायते, शतन् जस् अथवा शस्, शतन् सहस्रन् जस् अथवा शस् नाम नुमागमानन्तरं। कथयति, सर्वनामस्थाने च सम्बुद्धौ इति दीर्घे शतानि रूपं, नाम सर्वनामस्थाने च सम्बुद्धौ इत्यत्र दीर्घे सति नाम उपधा दीर्घो भवति खलु, शतान् इ जश्चसोः स्थाने तु शि इति आदेशः भवति, सः च पूर्वमेव सम्पादनीयः सः आदेशः। अतः यतोहि शि इति यावता न आयास्यति तावता सर्वनामस्थानपरकत्वं न लप्स्यते। अतः सर्वनामस्थानपरकत्वे सति प्रकृते शतानि, शतान् इ शतानि नाम उपधा दीर्घे सति शतानि सहस्राणि इति रूपम्, इति रूपद्वयं भवति। सम्यक्। कथयति, तत्र अट्कुवाङ्नुम् इति णत्वं विशेषः, नाम सहस्राणि इत्यत्र निमित्तं वर्तते रेफः, अतः अट्कुवाङ्नुं व्यवायेपि इत्यनेन णत्वं भवति। सहस्राणि इति रूपं सिद्धं भवति। समीचीनम्। अग्रे कथयति, इह तदागमाः इति न्यायेन नुमः अङ्गभक्तत्वात्, अर्थात् यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते, एषः बालमनोरमाकारः तां परिभाषां तदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इत्येवं पठति। अन्यत्र एषा परिभाषा यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते, नूतनः विषयः नास्ति एषः, पूर्वम् अस्माभिः असकृतश्रुतः वर्तते। नाम आगमः यस्य विधीयते तस्य एव अवयवभूतः भवति, तस्मात् पृथक् न भवति इति अस्य अर्थो भवति। एवं खलु। तर्हि प्रकृतेपि नुं विहितः वर्तते, कस्य, शत इति शब्दस्य, सहस्र इति शब्दस्य च। नुं विहितः यदि अस्ति तर्हि प्रकृते अयं नुम् अनयोः अङ्गभक्तत्वं भजते। नुमः अङ्गभक्तत्वम् अर्थात् अङ्गम् अत्र किं, यस्मात् प्रत्ययः विहितः तस्य एव भक्तः अयं नुं भवति। भक्तः नाम भागः अथवा अवयवः। कथयति, तदागमः इति न्यायेन नुमः अङ्गभक्तत्वात् शतन् शब्दसहस्रन् शब्दयोः नान्तसङ्ख्याशब्दत्वात्। इदानीं नुमि कृते शतन् इति या संख्या वर्तते सा संख्या नान्ता सम्पन्ना। एवमेव सहस्रन् इति या संख्या अधुना लब्धा वर्तते नुमः अनन्तरं नपुंसकलिङ्गे, सा संख्यापि नान्ता सम्पन्ना। वा न वा, नान्ता यदि सम्पन्ना तर्हि प्रकृते तत्र
तदेव जश्रसोः लोपः स्यात्। षणान्ताषट् इति प्रवर्तते, तदेव कथयन्नस्ति। नान्त नाम शतं शब्दसहस्रं शब्दयोः नान्तसङ्ख्याशब्दत्वात् षट्संज्ञायां षड्विः एतत् षणान्ताषट् इत्यनेन षट्संज्ञां प्राप्नुतः अधुना। सङ्ख्या द्वे अपि सङ्ख्ये शतं सहस्रम् इति च कथयति। नाम नान्तसङ्ख्याशब्दत्वात् षट्संज्ञायां सत्यां नाम षट्संज्ञा तत्र भवति इति कृत्वा षड्भ्यो लुक् इति जश्रसोर्लुक् स्यात्। जश्रसोः लुग् एव स्यात्। एवं खलु। नाम वस्तुतः तयोः स्थाने षि इति विहितः वर्तते, परन्तु षि शौ अपि जस्धर्मः शस्धर्मः तु अस्ति एव। अतः जस्धर्मं शस्धर्मम् आदाय तयोः लोपः स्यात्। यद्यपि षि इत्येतत् निमित्तीकृत्य नुम् आगतः वर्तते, यतोहि सर्वनामस्थानपरकत्वम् अपेक्षितं भवति, तथापि षि अर्थात् जसेव अस्ति, सः शसेव वर्तते स्थानिवद्भावात्। एवं खलु। अतः प्रकृते न जश्रसोर्लुक् इत्यनेन लुक् स्यात्। तर्हि किं शतानि इति रूपं लप्स्यते वा? न। शतान्, सहस्रान्, लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः सति शता सहस्रा इति किमपि अनिष्टं रूपं लभ्येत। एवं किल। अत आह किमाह शतानि इति मूले पश्यन्तु। शतानि सहस्राणि अग्रे कथयति व्याख्याता सर्वनामेति। अग्रिमां पङ्क्तिं पठामः। शतानि सहस्राणि इति सन्निपातपरिभाषया न लुकु। भवन्तः स्मरेयुः, अस्माभिः तथापि उक्तमासीत्। सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य। अत्र सर्वनामस्थानसंज्ञकं तत्र षि अपि च शत सहस्र इत्येतत् अङ्गमादाय उत्पन्नम्। उत्पन्नः कः? नुम्। सः नुम् इदानीम् अस्य एव सन्निपातस्य विघातकः न भवति। नाम षि सकाशात् उत्पन्नः। यावत्पर्यन्तं षि इति आदेशः न स्यात् तावत्पर्यन्तम् अस्य उत्पत्तिः भवितुं नार्हति स्म। सर्वनामस्थानसंज्ञके परतः एव अयं नुम् उत्पत्तिम् अर्हति। यदा तु अयं षि यदि तु तदेव यदि अस्य षि इत्यस्य एव लुक् जातः तर्हि अपेक्षितं रूपं सेत्स्यति वा? न खलु। तर्हि यस्य सकाशात् अयम् उत्पत्तिं प्राप्तवान्, यस्य कारणात् उत्पत्तिं प्राप्तवान्, यस्य आश्रयं स्वीकृत्य अयम् उत्पत्तिम् आत्मनः उत्पत्तिम् अथवा अस्तित्वं प्राप्तवान् नुम्, तस्य नाशकः न भवितुम् अर्हति। तस्यैव लोपं कारयेत्। षणान्ताषट् इति आहूय एतत् षड्भ्यो लुक् इति आहूय तमेव घातयेत् इति न भवति। कुतः? सन्निपातपरिभाषया। सन्निपातलक्षणो विधिनिमित्तं तद्विघातस्य। कथयति सर्वनामेति। अग्रे व्याख्याता एतमेव विषयं कथयन् अस्ति। कथयति सर्वनामस्थानं परत्वेन उपजीव्य। षि इति भवति खलु परतः, तद् उपजीव्य प्रवृत्तस्य। एवं खलु। तस्य सकाशात् स्वकीयं जीवनं सम्प्राप्य प्रवृत्तस्य नुमः सन्निपातपरिभाषया सर्वनामस्थानभूत जश्रसोः लुकं प्रति। सर्वनामस्थानत्वं जश्रसोः कुतः? तदेव षि इति आदेशकारणात्। कथयति लुकं प्रति निमित्तत्वाभावात् इत्यर्थः। नाम लुकं प्रति निमित्तत्वं न भवति, लुकं प्रति निमित्तत्वस्य अभावः भवति इत्यर्थः। इत्येवं तत्र उच्यते।
समीचीनम्। अतः शतानि सहस्राणि इत्यादीनि रूपाणि सिद्ध्यन्त्येव। एतावदुक्त्वा ततः इदानीं पञ्चन् शब्दस्य अन्यासु विभक्तिषु कानि कानि रूपाणि भवितुम् अर्हन्ति तदुच्यमानं वर्तते। व्याख्याता इङ्गितं करोति पञ्चभिः पञ्चभ्य इति। कथयति न लोपे रूपं नकारलोपे कृते इदं रूपं भवति। एवं किल। भिसि परतः न लोपः प्रातिपदिकान्तस्य पञ्चभिः तावदेव। भ्यसि परतः न लोपः पञ्चभ्यः तावदेव। एवं खलु। पञ्चमी विभक्तौ अपि पञ्चभ्यः इत्येव। सम्यक् कथयति व्याख्याता पञ्चन् आम् इदं षष्ठ्याः क्रमः खलु। अतः तत्र विशेषं कथयति पञ्चन् आम् इति स्थिते षट्चतुर्भ्यश्च इति नुटि न लोपे। एवं खलु। तस्य असिद्धत्वात् नामि इति दीर्घे अप्राप्ते आहा। पश्यन्तु स्थितिं बोधयति। पञ्चन् आम् इति अस्ति षट्चतुर्भ्यश्च इति रूपम् एवं रेफान्तानां पठनसमये इदं सूत्रम् अस्माभिः स्मृतं खलु। षट्चतुर्भ्यश्च इत्यनेन नुट् भवति। चतुर्णाम् इति साधितमासीत् खलु। तत्र षट्संज्ञकस्य उदाहरणम् अधुना उपस्थितं वर्तते। पञ्चन्नित्यस्य नान्तत्वात् सम्यक् नुट् भवति। का स्थितिः जायते पञ्चन न आम् पञ्चन नाम् इति भवति। कथं न लोपे नाम नकारलोपः भवति पञ्चन्नित्यस्य। केन न लोपः प्रातिपदिकान्तस्य। तर्हि का स्थितिः जायते पञ्चन् नाम क्षन्तव्यं पञ्च नाम इति स्थितिः जायते। कथयति तस्य असिद्धत्वात् न लोपस्य असिद्धत्वं वर्तते। न लोपः सुपस्वरसंज्ञा तुगविधिषु। एवं खलु। नुटि न लोपे न लोपः उच्यते खलु तस्य असिद्धत्वात् न लोपः सुपस्वरसंज्ञा तुगविधिषु। अस्तु नाम न लोपः असिद्धः वर्तते अर्थात् न लोपः न जातः वर्तते। नकारेण तत्र व्यवधानम् अस्त्येव इति। नामी इति दीर्घे अप्राप्ते तर्हि नामपरकत्वं न लभ्यते। पञ्च इत्यस्य न लोपस्य असिद्धतायां नामपरकत्वं न लभ्यते। नामी इति दीर्घे अप्राप्ते आहा। न लोपस्य असिद्धत्वं तु तदेव न लोपः सुपस्वरसंज्ञातु विधिषु इति। पूर्वत्र सिद्धं तु अस्ति एव परन्तु तस्य नियामकं पठितं खलु। न लोपः सुपस्वरसंज्ञातु विधिषु इति। सुविधिः प्रकृते वर्तते। सुपम् आश्रित्य जायमानः विधिः प्रकृते वर्तते। एवं किल। अतः नकारव्यवधानकारणात् प्रकृते नामी इत्यनेन दीर्घः अप्राप्तः न जायमानः वर्तते। तर्हि किं कर्तव्यं दीर्घस्तु अपेक्षितः यतोहि पञ्चानाम् इत्येव प्रयोगः अपेक्षितः। एवं किल। इत्यतः आह नाम तत्र सूत्रम् आरभ्यते। सूत्रारम्भः क्रियते। तच्च सूत्रं भवति एवं नोपधायाः इति। नोपधायाः इति यत् सूत्रं वर्तते अस्मिन् सूत्रे द्वे पदे स्तः न इति एकं पदम् अव्ययं भवति। इदम् उपधायाः इति च द्वितीयं पदं भवति। षष्ठ्यन्तम् इदं पदं भवति। षष्ठीविभक्तेः एकवचनान्तम् इदं पदं भवति। द्वे पदे आहत्य अत्र वर्तेते। प्रकृते ढ्रलोपे पूर्वस्य दीर्घोणः इति वक्ष्यते अग्रे। व्याख्याता कथयन् अस्ति नेति लुप्तषष्ठीकं
न उपधायाः इति। तत्र अव्ययपदं नास्ति, परन्तु लुप्तषष्ठीकं पदं वर्तते। षष्ठ्याः लुक् अत्र जातः वर्तते, अर्थात् नकारान्तस्य इत्येवं तत्र अवगन्तव्यम् इति अर्थः आगमिष्यति। कथयति अङ्गस्य इति अधिकृतं विशेषणम्। अङ्गस्य इति अधिकृतं यद् भवति तदस्य विशेषणं भवति। तदन्तविधिः, अतएव नकारान्तः इति अर्थः लप्स्यते अत्र। अग्रे कथयति ढ्रलोपे पूर्वस्य दीर्घोणः इत्यतः दीर्घः इत्यनुवर्तते। समीचीनं। नामी इति सूत्रं च, नामी इत्यस्य सूत्रस्यापि अनुवर्तनम् अत्र भवति। एवं किल। तदाह नान्तस्य इत्यादिना सूत्रार्थं पश्यन्तु। नान्तस्य उपधायाः दीर्घः स्यात् नामी परे। नकारान्तः यः शब्दः तस्य उपधायाः दीर्घः भवति, यदा नाम परतः भवति तदा। कथयति नलोपः इति। कथयति नलोपस्य असिद्धत्वात् प्रथमं दीर्घे। नलोपः तु न जातः वर्तते, सः तु असिद्धः वर्तते, अतः आदौ दीर्घः भवति। यतोहि नान्तावस्थायामेव तत्र दीर्घः कर्तव्यः खलु, वा न वा? एवं किल। ततः दीर्घः भवति, तर्हि पञ्चान्नाम् इति भवति। ततः न लोपः इत्यर्थः। तदनन्तरं वस्तुतः अत्र न लोपः कर्तव्यः। अतः पञ्चानाम् इति रूपं तत्र सिद्धं भवति इति भावः। पूर्वमेव न लोपः यदि क्रियेत, प्राप्तिः तत्रापि स्यात्, परन्तु तस्य असिद्धत्वं वर्तते, सः न सिद्धः नामी इत्यस्य दृष्टौ। एवं खलु। असिद्धः अतैव नोपधायाः इति यत्नः आरब्धः। अस्तु, भवान् असिद्धः एव भवतु, मम कृते तु नकारान्तः एव खलु भवान् नामी इति कथयति। परन्तु अहं तु अत्र पञ्चन् इत्यत्र चकारोत्र वर्तते, यः अकारः वर्तते तस्य दीर्घं कर्तुं न शक्नोमि, यतः अहं तु परतः नामं न प्राप्नोमि। अहं तु परतः भवन्तं पश्यन्नस्मि, भवन्तं नाम कं नकारं पश्यन्नस्मि। अतः मया अत्र दीर्घः कर्तुं न शक्यते। तर्हि सूत्रकारेण नामी इत्यस्य असामर्थ्यं पश्यता नान्तावस्थायामेव तत्र उपधः दीर्घार्थं नोपधायाः इति सूत्रम् आरब्धम्। एवं किल। अतः तत्र पञ्चानाम् इति रूपं च साधितम्। अग्रे पञ्चसु मूले रूपं पश्यन्तु। पञ्चसु पञ्चन् इत्यस्मात् सु इति प्रत्ययो भवति। सुप् सुप् सप्तमी विभक्ते बहुवचने। न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति। पञ्चसु इति रूपं सिद्धं भवति। एवमेव अन्याः याः संख्याः वर्तन्ते नान्ताः, तासामपि एवमेव रूपाणि। सप्त सप्त सप्तभिः, सप्तभ्यः सप्तभ्यः, सप्तानां सप्तसु, अष्टन् नवन् दशन्। अष्टन् शब्दे कश्चन अतिरिक्तोऽपि विशेषः वक्ष्यते, परन्तु अन्याः सर्वाः इमाः संख्याः नान्ताः इत्थं तत्र रूपाणि भजन्ते, अथवा एतेषाम् एवं रीत्या बहुवचने तत्र स्वरूपं भवति। समीचीनम्।
ततः अग्रे कथयति। परमेति मूले पश्यन्तु, परमपञ्चानाम् इति। परमाश्च ते पञ्च च इति विग्रहः। तर्हि परमपञ्चन् इति रूपं सिद्धं भवति। कथयति षड्भिः लुक् इत्यस्य तत्र रूपं किम् उक्तं, परमपञ्च इति, एवं खलु। कथयति षड्भिः लुक् इत्यस्य षट्चतुर्भ्यश्च इत्यस्य च आङ्गत्वात्, नाम एतद् विधिद्वयमपि अङ्गाधिकारे पठितं वर्तते। किं षड्भ्यो लुक् इत्यस्य सत्यं षट्चतुर्भ्यश्च इत्यस्य च आङ्गत्वात् अङ्गस्य इत्यधिकारे पठितं वर्तते इदं विधिद्वयमपि। अतः पदाङ्गाधिकारे तस्य च तदन्तस्य च इति कथयामः खलु। तदन्तेऽपि प्रवृत्तिरिति भावः, अतः तदन्ते अपि तत्र प्रवृत्तिः भवति इति भावः। एवं किल। अग्रे उच्यते प्रियाः पञ्च यस्य। आं तर्हि अस्तु, अग्रे अन्यः विचारः आरब्धः, परन्तु तर्हि परमपञ्चन् इत्यस्य अन्यानि रूपाणि तद्वदेव यथा पञ्चन् इत्यस्य साधितानि तावदेव। परमपञ्च परमपञ्च परमपञ्चभिः परमपञ्चभ्यः परमपञ्चभ्यः परमपञ्चानां परमपञ्चसु। अतः प्रकृते कर्मधारये अथवा समानाधिकरणसमासे पञ्चन् शब्दवदेव रूपाणि भवन्ति। परन्तु समासान्तरे कदाचित् एवं रीत्या रूपाणि नापि भवन्ति। अतः तद्विषये अग्रे उच्यमानं वर्तते। पश्यन्तु, प्रियाः पञ्च यस्य कश्चन वर्तते, तस्य पञ्चप्रियाः वर्तन्ते। ताः पुत्र्यो वा भवितुमर्हन्ति, मातरो वा भवितुमर्हन्ति। प्रसङ्गानुरोधेन तत्र विग्रहार्थः अस्माभिः अवगन्तुं शक्यः। प्रियाः पञ्च यस्य इति बहुव्रीहौ प्रियपञ्चन् शब्दः विशेष्यनिघ्नः त्रिलिङ्गः। प्रियपञ्चन् इति शब्दः सिद्ध्यति। बहुव्रीहिः वर्तते। बहुव्रीहौ निष्पन्नं रूपं विशेषणप्रायं भवति, नाम विशेषणत्वेन प्रयुज्यते प्रायशः। तत्र बहुव्रीहौ निष्पन्नानि च रूपाणि विशेष्यनिघ्नानि भवन्ति। यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य भवति तदेव लिङ्गं तदेव वचनं तदेव च तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेष्यस्यापि विशेषणस्यापि भवति। अतः कथयति विशेष्यनिघ्नः त्रिलिङ्गः, नाम विशेष्याश्रितः, विशेष्यस्य विभक्तिलिङ्गवचनादिकम् आश्रित्य प्रवर्तते इति। तर्हि प्रियपञ्चन् इति शब्दः पुल्लिङ्गेऽपि भवितुमर्हति, स्त्रीलिङ्गे अपि भवितुमर्हति, नपुंसकलिङ्गे अपि भवितुमर्हति। कथयति तत्र पुंवत्वे विशेषणाः। पुंवद्भावे सति कः विशेषः, सः विशेषः अग्रे उच्यमानः वर्तते इति भावः। तं विशेषं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च वैयाकरणसिद्धान्तकौमुद्याः हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 30 पाठः सम्पन्नतां। नमः सर्वेभ्यः श्रोतृभ्यः।